साईनाथ महाराज महाराजके जय हरे वनस्पतेरसोद्धोतो गन्धाढियो आग्रेय आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपं दर्शयामि साजञ्च व्रति मया दीपं गृहाण देवेश त्रैलोवक्यत्रिमिरापः दीपं दर्शयामि धूपदीपान्तरेण महानैवेद्यं निवेदयामि नाभ्या आसीदन्तरिक्षगोशीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिरदिशाः श्रोत्रात् तथा लोकाम् अकल्पयन् चतुष्कोणमण्डलं कृतवा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुदरां प्रादर्शो सत्यं त्वरतेन परिसञ्जाम नैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः नैवेद्यमध्ये पाणिं समर्पयामि पुनरनैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय सवाहा ॐ उदानाय सवाहा ॐ समानाय सवाहा ॐ ब्रह्मणे नमः नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि शेषोपचारार्थे प्रार्थना पूर्वकं नमस्करोमि